हरि ओ नम सर्वेभ्य अद विंशतिसहस्रतमर्ष से मे मस से एक दिनाक गीता प्रवेश प्रथम भाग से पंचचत्वारिंशत्तमकक्षार्थं सर्वेभ्यः स्वागतम्। ह्यस्तनकक्षायाः पुनःस्मरणम् एकवारं दृष्ट्वा वयम् अग्रे चरामः। यः वयं ततो दुःखतरं नुकिम् इत्यस्मिन् दशमे पाठे तत्र अभ्यासः पुनः तत्र नूतनौ द्वौ प्रत्ययौ अस्माभिः अधीतौ डतरच् डतमच्छौ डटमच् इति द्वौ प्रत्ययौ पुनः तत्र एका कथा अपि आसीत् तां कथामपि वयम् अधीतवन्तः। अग्रे नवदशे पाठे तत्र पुनः युक्ताहारविहारस्य इत्यस्मिन् पाठे तद्धितान्त अन्ये केषाञ्चन तद्धितान्तप्रत्ययानाम् अपि अध्ययनं तत्र वयम् आरब्धवन्तः। तत्र तद्धितः इत्युक्ते कः, तस्य अर्थः कः, पुनः कुत्र तद्धितप्रत्ययानां प्रयोगः भवति, पुनः कथं तत्र प्रत्ययानां योजनं, पुनः प्रक्रिया का भवति, एवं वयं तत्र परिचयं लघुपरिचयं प्राप्तवन्तः। तत्र पुनः तदनुसारम् अपत्यार्थे विद्यमानानां चतुर्णां प्रत्ययानाम् अण्ढक् ही ण्य एतेषां प्रत्ययानामपि किञ्चित् स्थूलतया अध्ययनं वयं कृतवन्तः। अत्र पुनः अस्माकं स्मरणार्थं एकवारम् अत्र उच्यते पुनः, अत्र तेभ्यः हिताः तद्धिताः तत्र प्रयोगेभ्यः उपयोगिनः तद्धितप्रत्ययाः इति उच्यन्ते। अत्र प्रयोगेभ्यः इत्युक्ते वाक्यप्रयोगेभ्यः, यथा कुरोः अपत्यानि पाण्डोः अपत्यैः सह अयुध्यन्त इत्यत्र कुरोः अपत्यानि इत्यस्मिन् स्थाने कौरवाः, पाण्डोः अपत्यैः इत्यस्मिन् स्थाने पाण्डवैः, एवं नूतनप्रातिपदिकानां प्रयोगं कृत्वा वाक्यस्य मधुरतां वर्धयितुं शक्नुमः। अतः कौरवाः पाण्डवैः सह अयुध्यन्त, अत्र पुनः कथम् अत्र कौरव पाण्डव शब्दयोः व्युत्पत्तिर्जाता इति पृच्छामश्चेत् तत्र कुरोः अपत्यानि, तत्र कुरु इत्येव मूलप्रातिपदिकं, तस्मात् अण् इति कश्चन तद्धितप्रत्ययः युज्यते, तेन कौरव इति शब्दः भवति, कौरव इति प्रातिपदिकं तस्मात् भवति। पुनः पाण्डोः अपत्यम् इत्यत्र पाण्डु इति मूलप्रातिपदिकं भवति, तस्मात् पाण्डु प्लस् अण् इति तद्धितप्रत्ययेन पाण्डव इति प्रातिपदिकस्य निर्माणं भवति। पुनः अत्र तद्धितप्रत्ययाः इत्युक्ते के इति पृच्छामश्चेत् येषां प्रयोगेण भिन्नेषु अर्थेषु नूतनप्रातिपदिकानां निर्माणं भवति ते तद्धितप्रत्ययाः इति उच्यन्ते। सो एतत् वयम् अधीतवन्तः। अग्रे अस्माकं पाठ्यक्रमे यथा पूर्वं मया उक्तं, यदि कश्चन तद्धितप्रत्ययः तत्र भवति इति पृच्छामः, कः प्रत्ययः भवति इति निर्माणात् पूर्वं तत्र किं प्रातिपदिकं वर्तते, तथैव कस्मिन् अर्थे अस्माभिः नूतनप्रातिपदिकस्य निर्माणं करणीयम्, एवम् अर्थः तथा किं प्रातिपदिकम्, एवं विषयद्वयं यदि अस्माभिः ज्ञायते तदानीं तदनुगुणम् उचितः प्रत्ययः अस्माभिः चेतव्यः भवति। अतः प्रथमम् अर्थः, कस्मिन् अर्थे अस्माभिः नूतनप्रातिपदिकस्य निर्माणं करणीयं, तथैव कस्य मूलप्रातिपदिकस्य नो चेत् कस्मात् मूलप्रातिपदिकात् नूतनप्रातिपदिकस्य निर्माणं करणीयम् इत्यपि अस्माभिः प्रथमं निर्णेतव्यं। तदनन्तरं तत्र उचितः कः प्रत्ययः वर्तते इति चित्वा तदनन्तरं यथानुगुणं तत्र प्रक्रियानुगुणं नूतनप्रातिपदिकस्य निर्माणं भवति। अत्र अतः पश्यामः चेत् अत्र अस्माकं पुस्तके अत्र सामान्यतया व्याकरणे तत्र शतधिकाः अर्थाः भवन्ति, तथैव अधिकाः प्रत्ययाः अपि भवन्ति, परन्तु सर्वे अपि अत्र न गृह्यन्ते अस्माकं पाठ्यक्रमे। केवलं केषाञ्चन एव अध्ययनं तत्र भवति, तथैव केषाञ्चन प्रत्ययानामेव अध्ययनम् अत्र भवति इति स्मरामः। अतः अपत्यार्थे इति पृच्छामश्चेत् तत्र चतुर्णां प्रत्ययानाम् अण् ढक् ञ
तथैव मधुपर्ते मतु इणिन् इति द्वौ प्रत्ययौ, तथैव भावार्थे त्वा तल् शै अण् हैन् एवं पञ्चप्रत्ययाः, तथैव इदमर्थे अण् इति एकः प्रत्ययः, पुनः पित्रार्थे डामः छिति एकः प्रत्ययः. एवम् एतेषां त्रयोदशानामेव अध्ययनमत्र भवति इति स्मरामः. अग्रे यदि प्रत्ययस्य निर्माणम् अस्माभिः कृतम् इति मन्यामहे, तदानीं तत्र अण् इति प्रत्ययं स्वीकुर्मः. तत् अनन्तरं कथं तत्र प्रक्रिया कथं भवति, पुनः अङ्गस्य कीदृशविशेषकार्याणि भवन्ति एवं पृच्छामः चेत् तत्र केषाञ्चन विशिष्टकार्याणाम् आवलिः अत्र वर्तते. अत्र यदि प्रत्ययस्य प्रत्ययः नीत्वा मीत्वा कित्वा भवति तदानीम् अङ्गस्य आदिवृद्धिः भवति इति दृष्टवन्तः. अत्र अ आ इति भवति चेत् आदिवर्णः आदिवर्णः न आदिस्वरः यदि अकारः वा आकारः वा भवति तस्मात् आकारः विधीयते. तथैव इकार ईकार एकार ऐकारयो ऐकाराणाम् ऐकारः भवति. तथैव उकार उकार ओकार औकाराणाम् औकारः, तथैव ऋकाराणाम् आरादेशः एवं विधीयन्ते, आदिवृद्धिः इति उच्यते. पुनः अन्तिमस्य अन्तिमस्वरस्य गुणः भवति यदा अङ्गः अङ्गम् ऊवर्णान्तं यदि भवति तर्हि अङ्गस्य अन्तिम वर्णः उकारः भवति, तस्य उकारस्य गुणः भवति, अतः उकारस्य ओ इति आदेशः भवति. तस्मात् परं यदि प्रत्यये विद्यमानैः स्वरैः तत्र पुनः सन्धिकार्यं भवति. अग्रे नकारान्तस्य अन्तिमनकारस्य लोपः भवति. नकारान्तप्रातिपदिकं भवति चेत् तस्य नकारस्य लोपः भवति. अनन्तरं ढकारादिप्रत्ययस्य एय इति आदेशः भवति. अत्र ढक् इति एकः एव प्रत्ययः अत्र वर्तते, अतः तस्य एव एय इति आदेशः. अन्यत्र सर्वत्र यथा प्रत्यये यादृशरूपं वर्तते तदेव तत्र अन्तिम अन्ते अपि भवति इति स्मरामः. अस्तु, इदानीम् अण् इति प्रत्ययः वसुदेवस्य अपत्यम्. अत्र सामान्यतया अपत्यार्थे विद्यमानानां प्रत्ययानां सर्वेषामपि सर्वेषां प्रयोगे अपि तत्र आदिवृद्धिः भवति इति ज्ञानं ज्ञेयमिति. अत्र अण्ढक् ई ण्य इति तत्र वसुदेवस्य अपत्यं पुमान्, अतः अपत्यम् इत्यस्य सन्तानः इति अर्थः भवति. अतः आदिविरुद्धो कृते वासुदेवः इति भवति. पुनः तदनुगुणम् कानिचन उदाहरणानि अपि दृष्टवन्तः वयम्. अग्रे ढक् इति प्रत्ययः, तत्र विशेषः कः इत्युक्ते स्त्रीभ्यो ढक् इति स्त्रीभ्यः ढक् प्रत्ययः भवति. यदि प्रातिपदिकं स्त्रीप्रातिपदिकं भवति चेत् ढक् प्रत्ययः प्रथमः विशेषः. द्वितीयः ढक् इत्यत्र ढकारादिप्रत्ययः, अतः एय इति आदेशः तस्य भवति. अतः उदाहरणं भवति विनतायाः अपत्यम् इत्यर्थे वैनतेय. अत्र विनता तत्र आदिवृद्धिः अपि भवति, पुनः एय इति अन्ते ढकारस्य आदेशः अपि भवति. अस्तु, अग्रे ञ् इति प्रत्ययः, अत्र अकारान्तेभ्यः प्रातिपदिकेभ्यः ञ् इति प्रत्ययः भवति. उदाहरणं वर्तते सोमदत्त प्लस् इङ्, अत्र सौमदत्ति इति भवति, अन्ते इकारः श्रूयते. अनन्तरं ण्य इति प्रत्ययः, अत्र कुर्वादिगणे अत्र विशेषतया कुर्वादिगणे ये प्रत्ययाः यानि प्रातिपदिकानि सन्ति तेषां कृते ण्य इति प्रत्ययः सामान्यतया भवति. उदाहरणं वर्तते अदितेः अपत्यम् इत्यर्थे आदिति प्लस् अण्य इत्यत्र आदित्य इति रूपं भवति. अत्र पुनः कुरुवादि अत्र कुरु इति आदिमः शब्दः भवति, अतः कुरु प्लस् पुनः अण्य इति प्रत्यये कृते तत्र कौरव्य इत्यपि रूपं भवति. कौरव आर् कौरव्य इति एवं रूपद्वयं तत्र भवति इति स्मरामः. सो एवम् एतावत्पर्यन्तं वयं ह्यस्तनकक्षायां समापितवन्तः. अत्र प्रश्नाः सन्ति वा? हरि ओम् महोदय, यदि अपत्यं स्त्रीलिङ्ग भवति तदा ईकार भवति सर्वत्र? आं सत्यम्. अत्र पुनः उदाहरणं वर्तते पर्वतस्य
अपत्यं स्त्री पार्वती इति भवति. अस्तु महोदय, नकारान्तस्य अन्तिम नकारस्य लोपः उदाहरणं किमपि अस्ति वा नकारस्य? नकारान्तस्य उदाहरणम् अहं वक्ष्यामि. अस्तु महोदय, ऐ टेल् दट् लिटिल् लेटर्. ओके ओके ओके, थेङ्क् यु. एनिथिङ्ग् एल्स्? नो, नथिङ्ग्, ओन्लि दीस् टु डौट्स्. नमस्ते महोदय, समानप्रश्नः एव. अण्प्रत्ययविषये अपत्यं पुमान् अपत्यं स्त्री अस्ति चेत् तदपि अण्प्रत्यय एव न? आम् आम्, अण्प्रत्ययः अपत्यं पुनः मीश् इति कश्चन पुनः स्त्रीप्रत्ययः तत्र भवति. जानकस्य पुत्रः अपत्यं स्त्री जानकी इत्युक्ते अण्प्रत्यय एव. करेक्ट्, जनकस्य अपत्यं स्त्री, अपत्यं स्त्री इति स्वीकुर्मः. जनक प्लस् अण् इति भवति, जानक भवति, जानक प्लस् नीश् इस् एस् इट् इस् एस् दे एस् वि नीड् टु मेक् अ प्रातिपदिकम् इन् द स्त्रीलिङ्ग, दर्स् अ प्रत्यय काल् नीश्. सो वेन् वि अटाच् नीश् इट् बिकम्स् जानकी. सो बट् द तद्धित प्रत्यय इस् अण्. हरि ओम् महोदय, डक् प्रत्ययविषये विनतायाः अपत्यं पुमान् वैनतेय खलु, तस्य प्रक्रिया पुनः एकवारं वदति वा? अत्र प्रथमं कः प्रत्ययः? डक् इति प्रत्ययः. तत्र प्रथमं सकारः इति भवति, किस् इति भवति, अतः आदिवृद्धिः भवति प्रथमं. पुनः अन्तिमनियमः सकारादिप्रत्ययस्य ए इति आदेशः भवति, तत्र नियमद्वयं भवति अत्र डक् प्रत्ययः. अतः विनता प्लस् डक् इति स्वीकुर्मः चेत् आदि वर्णः इकारः, आदिस्वरः इकारः, तस्य आदिवृद्धि वृद्ध्यादेशे तत्र इकारस्य ऐकारः भवति. अतः वि इत्यस्मिन् स्थाने वै इति भवति, वैनत्त इति भवति. पुनः तत्र अन्ते ढक् तत्र ककारः गच्छति, केवलं ककारः एव भवति, तस्य ए इति भवति, वैनत्त प्लस् ए वैनते. अस्तु महोदय, धन्यवादः. हरि ओं महोदय, आदिवृद्धिः निति ङिति किति एकवारं पुनः वदतु. कुत्र कथं जानामि नितीया ङितीया किति प्रत्यय प्रातिपदिकमेव दृश्यते वा? नाट् द प्रातिपदिकम्, अत्र निति ङिति किति इति स्वीकुर्मः चेत् नकारः ङकारः ककारः एते वर्णाः यदि प्रत्यये भवन्ति तर्हि तादृशते प्रत्ययाः णित् प्रत्ययाः, ङित् प्रत्ययाः, कित् प्रत्ययाः इति उच्यन्ते. प्रत्ययः कण्टेन्स् नकार. ओके, अच्छा अच्छा. अण्ड् प्रत्यय काल् इस् कित् इफ् द प्रत्यय कण्टेन्स् ककार. ओके ओके ओके, थेङ्क् यू, धन्यवादः. ओके, अग्रे गच्छामः. अत्र अग्रे अभ्यासः वर्तते, यथोदाहरणं योजयत, रिक्तस्थानं च पूरयत. सो केन् वि ट्रै, फार् एक्साम्पल् धृतराष्ट्रः, तस्य अपत्यं पुमान् इत्यस्मिन् अर्थे दुर्योधनः, एवमत्र अण्प्रत्ययः भवति. सो एवं वयं वक्तुं प्रयतामहे वा? सो केन् वि अटेम्प्ट् टु आफ् दीस् सेण्टेन्स् दीस् वर्ड्स्? हरि ओम्, धृतराष्ट्रः, दुर्योधनः, धार्तराष्ट्रः. धृ इत् प्लस् नुकारः भवति, आर् इति भवति अण्प्रत्यय योजने. सो इत् प्लस् आर् धार्तराष्ट्रे भवति. राधा
हरि ओम् अग्रे अपि वदति वा धृतराष्ट्रः दुर्योधनः धार्तराष्ट्रः द्वित् प्लस् ऋकारः भवति अत्र अण् प्रत्ययोजने ऋकारः आर् इति भवति ऋकारस्य स्थाने आर् इति भवति सो युद्ध प्लस् आर् धार्तराष्ट्रः अग्रे नेक्स्ट् वन् राधा इति राधा राधा राधायाः अपत्यं भुमान् राधेयः समीचीनं परन्तु अत्र किम् उचितं भवति राधा राधेयः ये ये इति भवति हरि ओम् कर्णः दशरथः दशरथः रामः दशरथस्य अपत्यं पुमान् दाशरथिः कः प्रत्ययः दाशरथिः हण्ट्रस् इन्ना अण् प्रत्ययस्य आदिवृत्तिः भवति अनन्तरम् इक् प्रत्ययः वा हरि ओम् जनकः जनकस्य अपत्यं स्त्री जानकी जानकी सीता सीता अत्र अण् प्रत्यय प्रत्ययस्य प्रयोगः भवति जनक प्लस् अण् जनक ईकार ईकारयोजनं भवति जानकी आदिवृद्धि अपि भवति जानकी सुमित्रायाः अपत्यं पुमान् सौमित्रः लक्ष्मणः अत्र अपि अण् प्रत्यय अण् प्रत्ययः वसुदेवः कृष्णः वसुदेवस्य अपत्यं पुमान् कृष्णः वासुदेवः आवृद्धि अञ्जना अञ्जनायाः अपत्यं पुमान् हनुमान् आञ्जनेयः समीचीनं हार्दिकं कः प्रत्यय सुभद्रा अस्तु समीचीनम् अग्रे आम् स्त्री प्रातिपदिकम् इत्यनेन डक् प्रत्ययः नमस्ते महोदय नमस्ते सुभद्रा सुभद्रायाः अपत्यं पुमान् सौभद्रा सौभद्रः अण् प्रत्ययः समीचीनम् अग्रे कुन्ती कुन्त्यायाः अपत्यं पुमान् कौन्तेय डक् प्रत्यय अर्जुनः
अग्रे अन्तिम द्वितीयः द्वितीयः अपत्यं पुमान् दैत्यः हिरण्यकशिपुः समीचीनम् अग्रे यथोदाहरणं रिक्तस्थलं पूरयत रघोः अपत्यं पुमान् राघवः तथैव पर्वतस्य अपत्यं स्त्री पार्वती अत्र प्रत्ययः अन् प्रत्ययः भवति सो तथा प्रयतामहे अत्र सोमदत्तस्य अपत्यं पुमान् सोमदत्तस्य अपत्यं पुमान् सोमदत्तीः सोमदत्तीः सौमदत्तिः सौ सोरि सौमदत्ति वृद्धि भवति खलु सौमदत्तिः इङ् इङ् प्रत्यय समीचीनम् अग्रे अग्रे पुत्रस्य अपत्यं पुमान् पौत्रः वृद्धि पुत्र उकारस्य वृद्धिः भवति औ पौत्रः पौत्रः आण् प्रत्यय अग्रे गच्छामः वृक्ष वृष्णेः अपत्यं पुमान् वाष्णेयः ढक् प्रत्ययः मनोः अपत्यं पुमान् अपत्यं दत्तमस्ति अत्र चिन्ता नास्ति कः प्रत्ययः तत्र दाक्षी अपत्यं पुमान् इ प्रत्यय इ प्रत्ययः आम् मनोः मनोः अपत्यं पुमान् मानवः अण् प्रत्ययः समीचीनम् अग्रे गच्छामः हरि ओं महोदय नमस्ते भगिन्याः अपत्यं पुमान् भागिन् अण् प्रत्यय आदिवृद्धिः भवति भागिन्येयः भागिनेयः भागिनेयः सो इट् बि डक् प्रत्ययः तदनन्तरं विनतायाः अपत्यं पुमान् वैनतेयः आदिवृत्ति अपि भवति ढक् प्रत्ययकारणेन वैनतेयः इति भवति भरतस्य अपत्यं पुमान् भारत अण् प्रत्यय इरावतः अपत्यं पुमान् ऐरावतः अण् प्रत्यय समीचीनम् So that's all for today. Thanks for watching this video online. If you have any queries or if you want to interact with teachers or students, log into forum.sanskrit.today. Subscribe to this channel sanskrit.today to watch more videos like this. Share this video with your friends and interested people or group. And if you have any suggestions or feedback, please post it on the comment section below. And finally, like this video. Thank you. Thanks for watching this video online. Let us meet in the next session. Dhanyavadaha.